நாராயணியம் 72வது தசகம். அக்ரூரர் கோகுலம் வருதல். कंसोत नारदगिराव्रजवासिनं त्वाम् आकर्ण्य दीर्णहृदयः स हि गान्धिनेयम् आहूय कार्मुकमकच्चलतो भवन्तम् आनेतुमेन महिनोत् अहिनाथसायिन् अक्रूर एष भवदङ्घ्रिपरश्चिराय त्वद्दर्शनाक्षममना चितिपालभीत्या तस्याज्ञयैव पुनरीक्षितुम् उद्यत स्वाम् आनन्दभारमतिभूरितरं बभार सोऽयं रतेन सुकृती भवतो निवासं गच्छन् मनोरथगणां स्वैदार्यमाणान् आस्वादयन् मुहुरपाय भयेन दैवं सम्प्रार्थयन् पतिन किञ्चिदपि व्यजानात् द्रक्ष्यामि वेदशतगीतगतिं पुमांसं स्पृश्यामि किं स्विदपि नाम परिस्वजेयं किं वक्ष्यते स खलु मां क्वनु वीक्षितः स्यात् इत्थं निनाय स भवन्मयमेव मार्गं भूयक्रमादभिविशन् भवदङ्घ्रिपूतं बृन्दावनं हरविरिञ्च सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं दशान्तरमवापन पङ्कजाक्ष पश्यन्न वन्दत भवद्विहृतिस्थिलानि पांशुस्भवेष्टत भवच्चरणाङ्कितेषु किं ब्रूमहे बहुजना हि तदापि जाताः एवं तु भक्तितरला विरला परात्मन् सायं स गोपभवनानि भवच्चरित्रगीतामृत प्रसृतकर्णरसायनानि पश्यन् प्रमोदसरितेव किलोक्यमानो गच्छन् भवद्भवनसन्निधिमन्यवासीत् तावद्ददर्श पशुदोहविलोकलोलं भक्तोत्तमागतिमिव प्रतिपालयन्तं भूमन् भवन्तमयमग्रजवन्तमन्तः ब्रह्मानुभूतिरससिन्धुमिवोद्वमन्तं सायन्तनाप्लवविशेषविविक्तगात्रौ द्वौ पीतनीलरुचिराम्बरलोभनीयौ अनातिप्रपञ्चधृतभूषणचारुवेषौ मन्दस्मितार्द्रवदनौ स युवां ददर्श दूराद्रतासमवरुह्य नमन्तमेनम् उत्थाप्य भक्तकुलमौलिमतोपगूहन् हर्षान्विताक्षरगिरा कुशलानुयोगी पाणिं प्रगृह्य सबलोत गृहं निनेत नन्देन साकममितादरमर्चयित्वा तं यादवं तदुदितां निशमय्यवार्तां गोपेषु भूपतिनिदेशकथां निवेद्य नानाकथाभिरिहतेन निशामनैषीः चन्द्रागृहे किमुत चन्द्रभगागृहे तु राधागृहेऽनुभवने किमु मैत्रविन्दे धूर्तो विलम्बत इति प्रमदाभिरुच्चैः आशङ्कितो निशिमरुत्पुरनाटपायाः गुरुवायूरप्प चरणं सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा।